सम्यक् वन्दे संस्कृतमातरं वन्दे संस्कृतमातरं। सर्वेभ्यः नमस्काराः। अस्माकं परममिदं सौभाग्यं यत् जगदीश्वरस्य भगवतः चन्द्रशेखरस्य प्रियायाः कामाक्षी देव्याः कृपाप्रसादेन पारंपरिक आधुनिक प्राच्य प्रतीच्य ज्ञान विज्ञान अध्ययन अध्यापन अनुसंधान कर्मनिरतस्य विश्वविद्यालयस्य अस्य द्वितीय दीक्षांत समारोहः अद्य महता वैभवेन समायोज्यमानः अस्ति। अस्मिन् दीक्षांत समारोहे अस्मान् अनुगृहीतुं समायाताः महानुभावाः परिषदि माम् अलङ्कुर्वन्तः सन्ति। तेषां समेषां वाचिकं स्वागतं विधानम् अस्माकं पवित्रतमं कर्तव्यमिति तदनुष्ठीयते। अस्मिन् मङ्गलमुहूर्ते भवतः समान स्वागतीकर्तुम् उपस्थितः अस्मि। कुमार भास्कर वर्मा संस्कृत पुरातन अध्ययन विश्वविद्यालयस्य द्वितीय दीक्षांत महोत्सवे हर्षकरे अवसरे अस्मिन् अस्मदाह्वानम् अङ्गीकृत्य समुपस्थितानां समेषां भवतां शुभोदयं नमः सुमाञ्जलिपूर्वकं स्वागतं च व्याहरामि। अति प्राचीनकालादेव स्वज्ञानप्रभा प्रकाशित भारतवर्षस्य अंतरंगे अस्मिन् असम प्रदेशे परम प्रतापिनो धर्मवीरस्य महाराजस्य कुमार भास्कर वर्मणः कीर्ति पताकायमानस्य विश्वविद्यालयस्य द्वितीय दीक्षांत महोत्सवे अध्यक्षपदम् अलङ्कुर्वाणाः असम राज्यस्य राज्यपालम् अधिष्ठाय राष्ट्रसेवं सम्पादयतः अस्मद् विश्वविद्यालयस्य श्रीमतः कुलाधिपति श्रीमान गुलाबचंद कटारिया महोदयः अद्य अत्र अस्माकं मध्ये उपस्थितः अस्ति। असौ महाभागः 50 अधिकवर्षाणि सार्वजनिकसेवायाम् अस्ति। राजस्थानराज्ये लब्धजन्मानः इमे छात्रावासतः एव राष्ट्रसेवावृतम् अङ्गीकृत्य अनवरतं समाजस्य राष्ट्रस्य च सर्वाङ्गीणविकासस्य विषये सदा चिन्तनतत्पराः भवन्ति। एतदर्थं नैकानि दायित्वानि निर्व्यूढानि। राजस्थान सर्वकारे गृह शिक्षा लोकोपयोगी विभागः पंचायत राज ग्रामीण विकास इत्यादि नैक मंत्रालयानां मंत्रिरूपेण कार्यं कृतवन्तः। तेषां संस्कृत अनुरागः विद्वत्ता च अस्मासु सर्वदैव प्रेरणां जनयति। एतादृशानां महानुभावानां कौलाधिपत्यं सर्वप्रकारेण अस्मद् विश्वविद्यालयस्य अतितरां शोभां वर्धयति। एते महानुभावाः अस्माकं निवेदनम् अङ्गीकृत्य दीक्षांत महोत्सवेऽस्मिन् अस्मान् अनुग्रहीतुं विशेषतः स्नातकान् छात्रान् च स्व आशीर्वचोभिः सम्भावयितुं समायाताः। अतः तेषाम् आदरणीयम् अङ्गीकृत्य स्वपक्षतः सकुलपति विश्वविद्यालय परिवार पक्षतः सविनयं सप्रश्रयं स्वागतं व्याहरामः। अस्मिन् दीक्षांत महोत्सवे तत्र भवत्सु समेषां पक्षतः स्वागतं सुस्वागतं कार्यक्रमस्य आध्यक्षं स्वीकर्तुं मार्गदर्शनं च कर्तुं प्रार्थयामि। अद्यतन स्नातकाः कृतभूरि परिश्रमाः सफलाः भवन्तु इति कामनया संदेशं दातुं समागतवद्भ्यः दीक्षांत संदेशकेभ्यः श्रीमान चमू कृष्णशास्त्री महोदयेभ्यः हार्दिकं स्वागतं करोमि। महोदयः भारत सर्वकारस्य शिक्षा मंत्रालयेन स्थापित उन्नताधिकारयुक्त भारतीय भाषा समितेः अध्यक्षः एवं भारत सर्वकारस्य शिक्षा मंत्रालयेन स्थापित उन्नताधिकारयुक्त भारतीय ज्ञान परंपरा समितेः सदस्यः अपि च नवदेहलीस्थ संस्कृत संवर्धन प्रतिष्ठानस्य कार्यदर्शी च अस्ति। संस्कृत भाषा क्षेत्रे महोदयेन कृतं कार्यं पुरस्कृत्य 17-2000 संवत्सरे भारत सर्वकारेण अयं महोदयः प्रतिष्ठापितो पद्मश्री पुरस्कारेण सभाजितः अस्ति। एषः महोदयः संस्कृत भाषां जनभाषां कर्तुम् अहर्निशं कार्यं कुर्वत्याः संस्कृत भारती इति जनान्दोलन संस्थायाः आरम्भकर्तृषु अन्यतमः। संस्कृत माध्यमेन सरल मानक संस्कृतेन च पाठनं करणीयमिति आग्रहवान् अस्ति महोदयः। संस्कृत जगति न कोऽपि तादृशः अस्ति यः एनं महोदयं न जानाति। मान्याः कुलाधिपति महोदयः
दीक्षांत भाषणार्थं श्री चमू कृष्णशास्त्री महोदयः आह्वातव्यः इति भवतां निर्णयः अत्यन्तं योग्यः अस्ति। अतः पुनः पुनः भवताम् अभिवादनं करोमि। महोदयः अस्माकं निवेदनम् अङ्गीकृत्य अस्मान् कृतार्थयितुं विशेषेण ज्ञानोपदेशगर्भितं दीक्षान्तभाषणम् उपस्थापयितुं तेन च स्नातकान् विद्यार्थिवृन्दं च उद्बोधयितुम् अत्र समायातः अस्ति। अतः महोदयं प्रति कृतज्ञतां ज्ञापयित्वा अस्माभिः सर्वैरपि विश्वविद्यालयपरिवारिकैः सप्रश्रयं स्वागतं विधास्यते। पुनरेकवारम् एवमेव अस्माकम् आह्वानम् अङ्गीकृत्य अत्र समागताः सन्ति। अस्य नलबारी प्रज्ञानगरी इत्यस्य जिल्ला आयुक्ता श्रीमती वर्णाली देका महोदया अत्र समागता अस्ति। सर्वेषां पक्षतः अहं तस्याः स्वागतं करोमि। एवमेव अस्माकं जिल्ला तत्र नलबारी जिल्लायाः अधीक्षक महोदया अस्ति श्रीमती सुप्रिया दास महोदया अपि अत्र आगता अस्ति। तस्यै अपि विश्वविद्यालयपक्षतः अहं स्वागतं व्याहरामि। एवमेव मान्यमान्याः विश्वविद्यालयीयाः न्यायपरिषदः कार्यपरिषदः वित्तसमितेः विद्वत्परिषदश्च सदस्याः विभागाध्यक्षाः सहाचार्याः सहायक आचार्याः कुलसचिवाः परीक्षानियन्त्रकाः आधारभूतसहकर्मचारिणः विश्वविद्यालयस्य प्रियतमाः छात्राः स्नातकोत्तर उपाधिभ्यां विभूषयिष्यमाणाः स्नातकाः अन्ये च प्रमुखाः अभ्यागताः गणमान्याः सम्माननीयाः नागरिकाः आमन्त्रिताः पत्रकारबान्धवाः भवतः सर्वान् अहं हृदयेन स्वागतं करोमि। द्वितीयस्मिन् दीक्षान्तसमारोहे अद्य 2023 संवत्सरे ये छात्राः उत्तीर्णाः परीक्षासु उत्तीर्णाः 340,400 छात्राः 443 स्टूडेंट्स् स्नातकाश्च प्रमाणपत्राणि अद्य स्वीकुर्वन्ति। तेषु 12 जनाः एम्फिल् उपाधिं प्राप्नुवन्ति। 366 स्टूडेंट्स् आर् गोइंग टू रिसीव स्नातक प्रमाणपत्राणि ग्रेजुएट एंड पोस्ट ग्रेजुएशन प्रमाणपत्राणि अद्य प्राप्नुवन्ति। एवमेव 8 शास्त्रेषु 25 छात्राः IMS इंटीग्रेटेड मास्टर्स इन संस्कृत 71 जनाः PG डिप्लोमा उपाधिं 360 जनाः सर्टिफिकेट इत्यादिकं स्वीकुर्वन्ति। अपि च 18 छात्राः नानाशास्त्रेषु विषयेषु च अत्यधिकान् अंकान् प्राप्य सर्वोत्कृष्टश्रेणीम् अलभन्त। एतेषां सर्वोत्कृष्टश्रेणीभागां छात्राणां कृते अद्य स्वर्णपदकानि अपि दीयन्ते अस्माभिः। एवमेव अस्माकं विश्वविद्यालये संस्कृतवेदाध्ययन संस्कृतसाहित्य सर्वदर्शन असमीया दर्शन शिक्षाशास्त्र राजनीति विज्ञानादिषु नैपुण्यम् अवाप्य एते छात्राः सर्वेपि स्वर्णपदक विजेतृभ्यः सर्वेभ्यः पुनरेकवारं सानन्दं हार्दं स्वागतं व्याहरामि। सर्वेभ्यः उपाधिप्राप्तेभ्यः छात्रेभ्यः स्वागतं व्याहरामि। अयं विश्वविद्यालयः असमसर्वकारेण 1920 संवत्सरे प्रतिष्ठापितो अस्ति। 2011 the university was established. विश्वविद्यालये एषः 12 अब्दान् परिपूर्य दिनदिन प्रवर्धमानः विराजते। अस्य मुख्यलक्ष्याणि संस्कृतभाषायाः शास्त्राणां च अध्ययन अध्यापनम् अनुसन्धानकार्यमाध्यमेन भारतीयज्ञानपरम्परायाः प्रचारः प्रसारश्च वर्तते। पूर्वोक्तलक्ष्यपूर्तये ये निरन्तरप्रयासरताः अस्मान् ये पूर्वतनाः परामर्शकाः कुलाधिपतयः कुलपतिः सप्रशयं प्रणम्यन्ते। यैः संदर्शिते मार्गे अयं विश्वविद्यालयः अनेकाः परियोजनाः कल्पयति। तन्माध्यमेन विश्वविद्यालयस्य पूर्णविकासः सञ्जायते। मान्याः विश्वविद्यालयोऽयं 2020 संवत्सरे NAC द्वारा राष्ट्रीय मूल्यांकन प्रत्यायन परिषद द्वारा प्रथम चक्रे B+ स्तरं प्राप्तमस्ति। एवमेव अस्माकं विश्वविद्यालयः 2020 तमे संवत्सरे विश्वविद्यालय अनुदान आयोगस्य 12B इति विशिष्टश्रेणी अपि समुपलब्धा अस्ति। एवमेव अस्माभिः 2022 तमात् संवत्सरात् नेशनल इंस्टिट्यूशनल रैंकिंग फ्रेमवर्क मध्ये भागग्रहणं क्रियमाणमस्ति। अस्मिन् विश्वविद्यालये
नवसंख्याकाः विभागाः सन्ति। पूर्वोक्तप्रकारेण वेद, सर्वदर्शन, न्याय, व्याकरण, साहित्यादि विषयाणाम् अध्ययन अध्यापन व्यवस्था अस्ति। अग्रिमेषु वर्षेषु अस्माभिः सङ्कल्पितमस्ति मीमांसा, धर्मशास्त्र, ज्योतिष, पुराणेतिहास, योग, संगीतं, नृत्यं, चित्रकला, सङ्गणकविज्ञानम् इत्यादयः विषयाः अपि अत्र आरप्स्यन्ते। एवं च अंतर्विषयक अनुसंधानार्थम अन्ये च विषयाः यथाकालम् आरप्स्यन्ते। अनेन सह केचन आधुनिक विषयाणां विभागाः अपि अस्माकं विश्वविद्यालये सन्ति, यथा असमिया, फिलासफी, एजुकेशन एंड पॉलिटिकल साइंस। अस्मिन् विश्वविद्यालये 22 पाठ्यक्रमाः अस्माभिः सञ्चाल्यन्ते। एवं व्याकरणे व्याकरणे न्याये अपि अस्माभिः नूतनविभागः उद्घाटितः। सर्वेषु विभागेषु विद्यावारिधि इति पाठ्यक्रमोपि चलति, PhD प्रोग्राम् अपि तत्र चलति। एवं नैके विभागाः सन्ति। अन्यत् अस्माकं UGC द्वारा विश्वविद्यालय अनुदान आयोगद्वारा राष्ट्रीयशिक्षानीतौ 2020 ड्यूयल् डिग्री प्रोग्राम निमित्तम् अनुमतिः दत्ता अस्ति। अतः एतस्य संवर्धनार्थम् अस्माकं विश्वविद्यालये KK हैण्डिक् स्टेट् ओपन् यूनिवर्सिटी स्टडी सेण्टर् अपि अस्माभिः तत्र आरम्भः कृतः अस्ति। न केवलं छात्राः, केचन अध्यापकाः अपि तेषाम् अध्ययनम् अनुवर्तयितुं तत्र एन्रोल्मेण्ट् कृतवन्तः सन्ति। अस्माकं अध्यापकाः, अस्माकं बलम्, अस्माकं शक्तिः अस्माकम् अध्यापकाः सन्ति। एते अध्यापकाः गतवर्षद्वये एतावत्पर्यन्तं 50 अधिक UGC केर् लिस्टेड् जर्नल् मध्ये स्वीय शोधलेखान् लिखितवन्तः। UGC केर् लिस्टेड् अनन्तरं पीर् रिव्यूड् जर्नल् मध्ये स्वीय शोधलेखान् लिखितवन्तः। 15 अधिक पुस्तकानि प्रकाशितवन्तः। They have published more than 25 books. एवं संगोष्ठ्यादिषु बहुत्र अस्माकम् अध्यापकाः सेमिनार् कान्फरेन्स् सर्वत्र भागग्रहणं कृत्वा प्रायः 75 मोर् देन् 75 रिसर्च् पेपर् तैः तत्र प्रकाशनं कृतमस्ति। एवम् अस्माकम् अध्यापकाः विविध संस्थासु गत्वा अपि भाषणानि प्रदास्यन्ति। अत्र न केवलं महाविद्यालय विश्वविद्यालयम् अपितु ते विद्यालयम् अपि गत्वा पाठनं कुर्वन्ति। महोदयः विद्यालयेषु अपि अस्माकम् अध्यापकानां तत्र मेण्टर्शिप् अपि तत्र सर्वकारेण आरोहण इति एकं स्कीम् अस्ति। तत्र अस्माकम् अध्यापकाः भागग्रहणं कृत्वा मार्गदर्शनं तत्र कुर्वन्ति। एवम् अस्मिन् विश्वविद्यालये इदानीम् एतावत्पर्यन्तं 84 छात्राः, there are 84 students who are pursuing PhD degree in 7 to 9 different शास्त्राः। एवम् अस्माकं विश्वविद्यालयेन स्नितिका इति एका शोधपत्रिका एन्युवल् मैगज़ीन् रिसर्च् जर्नल् अस्माभिः प्रकाशनं क्रियते। तेन सह भास्करद्युतिः इति नाम्ना पत्रिका अपि तत्र प्रकाशनं क्रियते। न केवलम् अध्यापकाः, अस्माकं शिक्षकेतर कर्मचारिणः नॉन टीचिंग स्टाफ ते अपि बहुत्र ट्रेनिंग प्राप्नुवन्ति। नाम टैली मध्ये तेषां ट्रेनिंग, रूसा मध्ये तत्र कथं भागग्रहणं करणीयम् इत्यादि, जम मध्ये नाम अस्माकं गवर्नमेंट इलेक्ट्रॉनिक मार्केटिंग यदस्ति तस्य व्यवहारः कथं करणीयं सर्वत्रापि ते भागग्रहणं कुर्वन्तः सन्ति। अस्माकं छात्राणां विषये अवश्यं मया वक्तव्यम्। इदानीम् अस्माकं विश्वविद्यालये 50-700 छात्राः पठन्ति। 750 students are studying in our university. तत्र अस्माभिः सहर्षं वक्तुम् इच्छामः वयं 90% more than 90% are girl students. We are proud to say that our students, more than out of 100, 90% are girl students studying in our university. UG, PG इत्यादि कक्षासु अत्र भवति। अस्माभिः नूतनमेकं कृतं, ये अंडर ग्रेजुएट प्रोग्राम मध्ये पठितुम् आगच्छन्ति तेषां कृते पूर्व अर्हता 10+2 मध्ये संस्कृतम् अनिवार्यं न कृतम् अस्माभिः। ये केपि 10th and 12th विथौट् संस्कृत आल्सो दे आर् गिवन् अड्मिशन् इन् अवर् यूनिवर्सिटी। तथा अस्माभिः नियमेषु शैथिल्यमानितं, येन सर्वेपि छात्राः ये प्रविशन्ति नूतनतया संस्कृतज्ञानं विना तेभ्यः प्रथममासे अस्माभिः संस्कृतसम्भाषण शिबिरं प्रचाल्य आवर्षं तेषां कृते अनुवर्तनकक्षाः तत्र भवन्ति। अस्माकम् अध्ययन अध्यापनं संस्कृतविभागेषु सर्वत्रापि संस्कृतमाध्यमेन चलति। एवम् आधुनिकविषयेषु न केवलम् आङ्ग्लभाषया, तत्र असमिया भाषया अध्ययनम् अध्यापनं, प्रादेशिकभाषासु अध्ययनम् अध्यापनं करणीयमिति यः सङ्कल्पः अस्ति राष्ट्रीयशिक्षानीतेः, तस्य क्रियान्वयनम् अस्माकम् अध्यापकाः कुर्वन्तः सन्ति अत्र। एवमेव छात्राः बहुषु कार्यक्रमेषु स्पर्धासु भागग्रहणं कृतवन्तः। एकम् उल्लेखम् अहं कर्तुम् इच्छामि। असोसिएशन् ऑफ इंडियन यूनिवर्सिटीज
अत्र विश्वविद्यालयसङ्घेन नार्त् ईस्ट् मध्ये पूर्वोत्तरभारते कल्चरल् फेस्टिवल् काम्पिटेशन् तत्र चालनं कृतमस्ति। सहर्षं वक्तुम् इच्छामि, कल्चरल् प्रोसेशन् मध्ये सांस्कृतिकयात्रा इति एका स्पर्धा भवति, तत्र अस्माकं विश्वविद्यालयेन प्रथमपुरस्कारः प्राप्तः। 15 विश्वविद्यालयेषु अस्माकं विश्वविद्यालयः प्रथमपुरस्कारं प्राप्तवान्। एवं सर्वत्रापि अस्माकं छात्राः प्रेष्यन्ते। इदानीम् अद्य अस्माकं छात्राः अयोध्यायाम् अखिलभारतीय संस्कृत तत्र छात्र प्रातिभ समारोहः शास्त्रार्थ स्पर्धाः चलन्ति। तत्र 13 छात्राः विविधशास्त्रेषु भाषणस्पर्धासु अन्त्याक्षरी समस्यापूर्ति इत्यादिषु भागग्रहणं कर्तुम् अयोध्यायाम् इदानीं तत्र सन्ति। श्वः अन्तिमदिनं तत्र भवति। एवम् अस्माकं छात्राः बहवः सर्वेषु विभागेषु नेट् JRF परीक्षासु उत्तीर्णाः सन्ति। इदानीमेव गतवर्षे प्रायः 15 अधिकजनाः उद्योगे नियुक्ताः तत्र सन्ति। बहुत्र तत्र विद्यालयेषु नियुक्ताः, कालेजेस् मध्ये यूनिवर्सिटीस् मध्ये नियुक्ताः सन्ति। विश्वविद्यालयस्य उद्देशं पूरयितुम् अस्माभिः विविधसंस्थाभिः सह MOU तत्र क्रियते। विशेषरूपेण संस्थाद्वयोः नाम अत्र कथयितुम् इच्छामि। BAPS इति एका संस्था भवति, बोचासनस्वामी अक्षरपुरुषोत्तम स्वामिनारायण संस्था इति देहल्यां। तैः सह अस्माभिः दर्शनेषु स्वामिनारायणदर्शनस्य पाठनं यदि क्रियते तैः प्रतिसंवत्सरं प्रतिमासं तस्य शोधछात्रस्य कृते 2000 रुपीस् स्कालर्शिप् दातुं ते अङ्गीकृतवन्तः सन्ति। अग्रिमवर्षेषु सर्वदर्शनविभागे ये शोधकार्यं कर्तुम् इच्छन्ति तेभ्यः 2000 रूप्यकं स्कालर्शिप् फार् PhD स्कालर् ते यच्छन्ति। एवमेव संस्कृतभारती इति या संस्था भवति, उत्तरपूर्वाञ्चलन्यासेन सह अपि अस्माभिः MOU कृतमस्ति। एतस्य मुख्यम् उद्देशं ये अस्माकं छात्राः सन्ति तेषां सर्वेषां कृते संस्कृतभाषायां ते दक्षाः भवेयुः, तेषां कौशलं कम्युनिकेशन् स्किल् वर्धेत। तदर्थं संस्कृतभारत्या सह अस्माभिः MOU कृत्वा संस्कृतबालकेन्द्रं सञ्चालयितुं प्रायः 50-100 बालक-बालिकानां कृते अस्माभिः प्रशिक्षणं दत्तमस्ति। तेन प्रशिक्षणेन नल्बारी जिल्लायां 17 बालकेन्द्राणि चलन्ति। तत्र 17 बालकेन्द्रेषु 700 बालाः संस्कृतस्य अध्ययनं कुर्वन्ति। महोदयः तेषां सर्वेषाम् आह्वानम् अत्र कृतमस्ति। बालकेन्द्रे कुलाधिपतिमहोदय तत्र ये बालकेन्द्रे भागग्रहणं कुर्वन्ति ते छात्राः अपि अस्माभिः आहूताः। दीक्षान्तसमारोहः नाम किं भवति, कथं भवति इति द्रष्टुं ते साक्षात् अत्र उपविष्टाः सन्ति। एवं बहुविध कार्यक्रमाः सन्ति। अस्माकं भावी योजना एका अस्ति, तद् उक्त्वा अहं विरमामि। अस्माकं भावी योजनासु मुख्ययोजना अस्ति, नल्बारी जिल्लायां बहवः संस्कृतस्य अध्ययनं कर्तुम् इच्छन्ति। दिने प्रातः आरभ्य सायङ्कालपर्यन्तं ते अध्ययनं कर्तुं न शक्नुवन्ति। तेषां महती इच्छा वर्तते। अहं यत्र यत्र गच्छामि सर्वेपि वदन्ति कृपया अस्माकं कृते संस्कृत अध्ययनस्य अवसरं कल्पयतु इति। एवम् एतद् मनसि विधाय अस्माभिः अस्माकं चमुकृष्णशास्त्रिमहोदयस्यापि एकं तत्र आदर्शं स्वीकृत्य नल्बारी जिल्लायाम् अग्रिमशैक्षिकसंवत्सरात् संस्कृतसान्ध्यमहाविद्यालयः वयम् अत्र आरम्भं कर्तुम् इच्छामः। We are going to start Sanskrit Evening College in Nalbari next academic year आरभ्य, येन सर्वेषामपि प्रातः आरभ्य सायंपर्यन्तम् अन्यत्र कार्यं कुर्वन्ति। अत्र अस्माभिः सह अस्ति MNC कालेज् अस्ति, तत्र अस्माभिः MOU कृतमस्ति। कक्षाः अग्रिम जुलै मासतः संस्कृत इवनिङ्ग् कालेज् आरम्भः तत्र भवति। सर्टिफिकेट् डिप्लोमा इत्यादि पाठ्यक्रमाणां तत्र आरम्भः भवति। एवं रूपेण बहुविध कार्यं कृत्वा अयं विश्वविद्यालयः अग्रे सरन्नस्ति। एतस्य सर्वस्यापि पृष्ठभूमौ अस्ति अस्माकं बलं यच्छन्ति अस्माकं मान्याः कुलाधिपतयः। अतः तेभ्यः पुनरेकवारम् अहं स्वागतं विहाय अत्रैव समर्पयामि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। जयतु संस्कृतं, जयतु भारतम्।